भाइहरू, आज हामी श्रीमद् भागवत प्रथम स्कन्द द्वितीय अध्याय हामी पाठ पारायण गर्न सिक्न लागिरहेका छौँ। ध्यान दिएर पढ्नु होला। अथ द्वितीयोऽध्यायः। व्यास उवाच इति सम्प्रश्न संहृष्टो विप्राणां रौमहर्षणि प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे। सुत उवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यम् मनुपेतमपेतकृत्यम् द्वैपायनो विरहकातराजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुस् तं सर्वभूतहृदयं मुनिमानतोऽस्मि। सर्वभूतहृदयं मुनिमानतोऽस्मि। यः स्वानुभावमखिल श्रुतिसारमेकम् मखिल श्रुतिसारमेकम् अध्यात्मदीपमतितीर्षतां तमोन्धम् अध्यात्मदीपमतितीर्षतां तमोन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनां। व्याससूनुमुपयामि गुरुं मुनीनाम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुनयः साधु पृष्टोऽहम् भवद्भिर्लोकमङ्गलम्। यत्कृतः कृष्ण सम्प्रश्न येनात्मा सुप्रसीदति। येनात्मा सुप्रसीदति। स वै पुंसां नरो धर्मो स वै पुंसां परो धर्मो य
यतो भक्तिरदोक्षजे यतो भक्तिरदोक्षजे अहैतुक्य प्रतिहता ययात्मा सम्प्रसीदति वासुदेवे भगवती भक्तियोगः प्रयोजितः जनयत्यासु वैराग्यम् ज्ञानं च यदहैतुकम् धर्म स्वनुष्ठितः पुंसाम् विश्वक्सेन कथासु यः नोत्पादयद्यतिरतिं श्रमयेव हि केवलम् धर्मस्य ह्यपवर्गस्य नार्थोऽर्थायोपकल्पते नार्थस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः कामस्य नेन्द्रिया प्रीतिर् लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यश्चेह कर्मभिः वदन्ति तत्त्वविदास् तत्त्वं यज्ज्ञानमद्वयम् ब्रह्मेति परमात्मेति भगवानिति शब्द्यते तच्छ्रद्दधाना मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया अत पुंभिर्द्विजा श्रेष्ठा वर्णाश्रम विभागसः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम् तस्मादेकेन मनसा भगवान् सात्वतां पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा ध्येयः पूज्यश्च नित्यदा यदनुध्यासिना युक्ता कर्म ग्रंथि निबंधनम् छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिम्
शुश्रूषो श्रद्दधानस्य शुश्रूषो श्रद्दधानस्य वासुदेव कथारुचिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिसेवनात् शृण्वतां स्वकथां कृष्णः पुण्यः श्रवणकीर्तनः हृद्यन्तस्थो यभद्राणि विधुनोति श्रुहेत् सताम् नष्टप्रायेष्व भद्रेषु नित्यं भागवत सेवया भगवत्युत्तमा श्लोके भगवत्युत्तमा श्लोके भक्तिर्भवति नैष्ठिकी तदा रजस्तमो भावा कामलोभादयश्च ये चेतयेतैरनाभिद्धम् स्थितं सत्त्वे प्रसीदते एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानम् मुक्तसङ्गस्य जायते विद्यते हृदयाग्रन्थे छेद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे अतो वै कवयो नित्यम् भक्तिं परमया मुदा वासुदेवे भगवते कुर्वन्त्यात्मप्रसादनीम् सत्वं रजस्तम इति प्रकृतेर्गुणास्तैर्तम इति प्रकृतेर्गुणास्तैर्युक्तः परपुरुष एकैहास्य धाते परपुरुष एकैहास्य धाते स्थित्यादयो हरिविरिञ्चि हरेति संज्ञा हरिविरिञ्चि हरेति संज्ञा श्रेयांसि तत्र खलु सात्वतनो नृणां स्युः तत्र खलु सात्वतनो नृणां स्युः पार्थिवा दारुणो धूमास् तस्मादग्निस्त्रयीमयः
तमसास्तु रजस्तस्मात् सत्वं यद् ब्रह्मदर्शनम् भेदिरे मुनयो थाग्रे भगवन्तमधोक्षजम् भगवन्तमधोक्षजम् तमधोक्षजम् सत्वं विशुद्धं क्षेमाया कल्पन्ते येनुतानिह मुमुक्षवो घोररूपान् हित्वा भूतपतिनथ हित्वा भूतपतिनथ हित्वा भूतपतिनथ नारायण कला शान्ता भजन्ति ह्यनसूयवः रजस्तमः प्रकृतयः समशीला भजन्ति वै पितृभूत प्रजेशादीन् श्री ऐश्वर्य प्रजेप्सवः वासुदेव परा वेदा वासुदेव परामखाः वासुदेव परा योगा वासुदेव परः क्रिया वासुदेव परं ज्ञानम् वासुदेव परं तपः वासुदेव परो धर्मो वासुदेव परा गति स एवेदं ससर्जाग्रे स एवेदं ससर्जाग्रे भगवानात्ममायया सदसद्रूपया चासौ द्रूपया चासौ गुणमय्या गुणो विभो तया विलसिते स्वेषु गुणेषु गुणवानिव अन्तः प्रविष्ट आभाते विज्ञानेन विजृम्भितः यथा ह्यवहितो वह्निर् दारुस्वेकः स्वयोनिषो स्वेका स्वयोनिषो नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैर्
भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन लोकान् वै लोकभावनः लीलावतारानुरतो देवतीर्यं नरादिषु श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने द्वितीयोत्सवः। हरये नमः। वासुदेवाय नमः। अस्तु। नमो नमः। सर्वेभ्यो नमो नमः।